अथ एकाचत्वारिं शोध्यायः श्री सद्गुरु रूपात्रे मयैव भुक्तं नमृतं यमरोहं दशंशयः एवम् मुने रुदङ्गस्य महान् गर्वो भजयते तमानिये निजं शिष्यं वैदस्तु मुनिपुङ्गवः कृपया बोधया मसे विष्णुतत्त्वं सुनिर्मलम् वैद उवाच अनित्यम् असुखं लोकं सर्वं पश्य महामते जीवनं वा सुखं वापि ब्रह्मणोऽपि न शाश्वतम् आशिष्ठो वा दुर्दिष्टश्च बलिष्ट श्रीमतं वरः श्रोत्रियश्चाकामहतो मनुष्यानन्दमाप्नुयात् तस्मात् शतं पितॄणां च देवानां शतमुत्तरम् इन्द्रस्यापि तस्मात। शतं तस्मात् शतं देवगुरोस्ततः प्रजापते शतं तस्मात् ब्रह्मणश्च ततः शतम् एवं परिमितं सर्वं सुखं नश्वरमेव हि सत्यं ज्ञानमनं तं तत् परं ब्रह्मैव शाश्वतं तद्विज्ञाय परां शान्तिं प्राप्नोति न हि संशयः कार्तवीर्यर्जुनादीनाम् अष्टैश्वर्यजुषामपि भयं दुःखमबूध्वन्त पूर्वं रामादिभिः किल अमराणां निर्जराणाम् इन्द्रादीनां दिवौकसां हिरण्यरावणाद्यश्च महद्भयम् उपागतम् स्वकर्मणामरत्वं च प्राप्य केचिद्दिवं नराः क्षीणे पुण्ये मर्त्यलोके पतन्ति अनुशयाः पुनः अमरत्वम अनित्यम स्यात् यतः कर्म समर्जितं तन्नमर्त्यं यदानित्यं स्यात् विचारय महामते जगतपते ब्रह्मनोपि परार्धद्वय जीविनः काले परिमितं नूनं तथा तं लोकवासिनां आपेक्षिकं च अमृतत्वं विचार्यैव पुनःपुरः वैराग्यं आप्न्य धीरः च अब्रह्मश्वशरीरान्तम् अनित्यं सर्वमेव हि ब्रह्मैव शाश्वतं सत्यं चिन्मात्रं परमं सुखं स्वरूपत्वेन तद्ब्रह्म विज्ञाय गुरुवाक्यतः मृत्युं जयति जानाति स्वरूपं न मृतं परं न जन्ममरणं तस्य स्वरूपं जानतः सदा यज्जायते तन्म्रियते तस्य किं परमात्मनः अविज्ञाय स्वरूपं तत अमृतं प्राप्तुमिच्छता अमृतं दुर्लभं तेषां कोटिकल्पंतरेश्वपि न तत्सयाद अमृतं वत्सानि पीतम यत्वायापथि बज वैकुंठनातम त्वं अमृतत्वं प्रदास्यति श्री सद्गुरुर्वाचै एवम् निबुदितस्य शिषो दृढ वैराग्य संयुतः विष्णुम् आराधयामास देवं वैकुण्ठनायकम् सहस्रफणमण्डले रत्नेषु राजमानेषु प्रतिबिम्बितविग्रहम् सुगन्धशीतमृदुरावर्त अनन्ताङ्गमण्डलं सुखयं तं स्वसम्बन्धात् पश्यतामपि लोचनं शङ्खचक्रधरं देवं जानुन्यस्तकराम्बुजम् आलम्बितपदाम्बोजम् आश्रितिर्भक्तमण्डलैः प्रसन्नवदनं शान्तं पद्मपत्रायते क्षणं कृपार्दृहृदयं विष्णुं शरणागतवत्सलम् नित्यं परिष्वक्त वक्षसं कौस्तुभोज्वलं नीलया च श्रिया भूम्या समेतं निरवद्यया दीर्घकालकृतेनापि तपसा मुनिसत्तमः ददर्श दृढ़ तुष्टावपुरुषोत्तम उत्तंग उवाच सदा भक्ताः तुष्णु परमं पदम न ब्रह्म न रुद्रश्च न देवा मुनय परे अब्रह्म भुमना पुनरावर्तिनो हरे यद्वात ताम पर तम न कर्मणा न प्रजया प्राप्यते तत्परं पदं संन्यासेन कृतेनैव सर्वत्यागेन लभ्यते सर्वं साध्यं परित्यज्य तथा सर्वं च साधनं त्वामेकं शरणं यामि मुक्षुः मोक्षदायकं नाम्नापि त्वं मुकुन्दोऽसि न मोक्षदायकः पदं तवैव परमं ह्याम्नातिश्रुतिरव्यया शङ्करा ज्ञानमन्विच्छेत् मोक्षमिच्छेत् जनार्दनात् मनुष्यातः त्वमहम् शरणं गतः गणिकाजामिळादीनाम् गृध्रस्य च गजस्य च परम् पदं पुरा दत्तम् वदान्येन त्वया प्रभो ब्रह्मादयः सुराः सर्वे वसिष्ठाद्याश्च तापसाः परम् पदं न सम्प्रापुः किं पुनर्मादृशो जनः विविधा सद्गतिर्लोके विहिता ह्युत्तरोत्तरा तां तां नूनं प्राप्नुवन्ति तेन तेनैव कर्मणा तारतम्यं विलोक्यत्वं तत्तत्कर्मानुवर्तिनां पदं ददासि कृपया परया समदर्शनः भक्त्याश्च तारतम्यं त्वं विलोक्यैव ददासि किं क्षीराब्धिमुख्यस्थानेषु त्वत्पदेषु जनिं प्रभो अथवा स्वयमेव त्वं स्वच्छंद गतिरीश्वर स्वपाषदे तत्र तत्र विराजसे यथा तथा वास्तु विष्णु त्वत्स्वरूपं तो सुनिर्मलं प्रकाशय परं नित्यं मत्स्वरूपं च विद्यते हृदय ग्रंथिः छिद्यन्ते सर्व संशयाः क्षीयन्ते मम कर्माणि महेश्वरे स्वरूप्यक्यं तु विज्ञाय जीवात्म परमात्मनो अतः परं न वै किञ्चित् प्राप्तुं वा ज्ञातुमेव वा श्रीभगवानुवाच सत्यमेव महाभागा त्वदुक्तं तो न हि संशयः त्वमेवाहमहं तो त्वं हि चिन्मयत्वान् महामुने मामेकं परमं नित्यं कूटस्थं व्यापकं तथा महान्तं विभुमात्मानं मत्वा धीरो न शोचति एतद्धि परमं ज्ञानं एतद्धि परमं पदम् एतस्मान्न परं प्राप्यं येयं च न परं तथा श्रीसद्गुरुरुवाच इत्युक्त्वा भगवान् सद्यः तत्रैवान्तर्दधे हरिः तदेतत्परमं परमं स्थानं तङ्गस्य तपोवनम् उत्तङ्गतीर्थतीरे तु दृष्ट्वा वैकुण्ठनायकं संसारपाशनिर्मुक्तः प्राप्नोति परमं पदम् श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिकाजीवनस्मरणं गोविन्दा गोविन्दा इति श्री श्रीकृष्णप्रेममहाप्रभुविरचिते दिव्यदेशवैभवे तृतीय भागे श्री वैकुंठनाथ महात्म्य मैक चुरीशोध जय बोलो प्रेमी केंद्र सद्गुरु महाराज की जय